केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। राष्ट्रीय संस्कृत संस्थानस्य शृङ्गेरी परिसरान्तर्गत मुक्तस्वाध्यायपीठस्य ध्वनिपाठे स्वागतं व्याहरामि। अद्य वयं साहित्यदर्पणस्य द्वितीयपरिच्छेदस्य द्वितीयं पाठं शृणुमः। गतपाठे वाक्यस्य लक्षणं किम् इति अस्माभिः अवलोकितम् आसीत्। तत्र तावत् वाक्यस्य लक्षणं वाक्यं स्याद् योग्यताकाङ्क्षा शक्तियुक्तः पदोच्चयः इत्युक्तम्। एवं सति योग्यता आकाङ्क्षा आसक्तियुक्तः पदसमूहः वाक्यम् इति लक्षणम् अस्माभिः अवगतम्। तर्हि पदोच्चयः वाक्यम् इति उक्तमस्ति। पदोच्चयः कः? पदसमूहः इत्यर्थः उक्तः। तर्हि पदं किं तस्य विशिष्टं लक्षणम् इति अस्माभिः ज्ञातव्यम् अस्ति। तदर्थम् आचार्य विश्वनाथः पदलक्षणम् एवं प्रस्तौति। ग्रन्थपङ्क्तिं पश्यामः। वर्णाः पदं प्रयोगार्हा नन्वितैकार्थबोधकाः इति। कथं? वर्णाः पदं प्रयोगार्हा अनन्वित एकार्थबोधकाः। तत्र समासः अस्ति। समासे पदच्छेदः मया उक्तः। प्रयोगार्ह अनन्वित एकार्थबोधकाः इति। एवं सति प्रयोगार्हाः अनन्विताः एकार्थबोधकाः च वर्णाः पदं भवितुम् अर्हन्ति। अत्र पदलक्षणे उक्तानां त्रयाणाम् अपि पदानां सामान्यतः अस्माकं परिचयः अस्ति। एते त्रयः शब्दाः पदलक्षणे किमर्थम् उक्ताः? वर्णस्य विशेषणत्वेन किमर्थम् उक्ताः इति अग्रे वृत्तौ स्पष्टीकरोति आचार्य विश्वनाथः। वर्णाः पदं प्रयोगार्हा नन्वितैकार्थबोधकाः इति पङ्क्त्यनन्तरं किम् अस्ति? यथा घटः। घटः इति शब्दः। घटः इति वर्णसमूहः पदं भवितुम् अर्हति। वाक्यं नास्ति, पदं भवितुम् अर्हति इति विश्वनाथः उदाहरणं ददाति। तर्हि तेषां त्रयाणां पदानाम् उपयोगः केषां? प्रयोगार्ह अनन्वित एकार्थबोधकाः इति त्रयाणां पदानाम् उपयोगः किमर्थं कृतः? तस्यापि विवरणम् अग्रे अस्ति। प्रयोगार्हेति प्रातिपदिकस्य व्यवच्छेदः। प्रयोगार्हाः इत्युक्तं किमर्थं? प्रातिपदिकं पदं न भवति। राम इति केवलम् अस्ति। रामः इति विसर्गः नास्ति, केवलं राम इति। तद् पदं भवितुं नार्हति। किमर्थं? तत्रापि वर्णसमूहः अस्ति। वर्णसमूहः पदम् इत्युक्तं वर्णसमूहः अस्ति। तथापि तत् पदं भवितुं न अर्हति। किमर्थं? प्रयोगार्हत्वं नास्ति। संस्कृते केवलस्य प्रातिपदिकस्य प्रयोगः न कर्तव्यः। न केवलं प्रकृतिः प्रयोक्तव्या न वा प्रत्ययः इति नियमः अस्ति। प्रकृतिः इत्युक्ते प्रातिपदिकं, यथा राम, हरि, भवत् इत्यादिकम् अस्ति। तद् प्रातिपदिकं, केवलस्य प्रातिपदिकस्य प्रयोगः नास्ति। प्रातिपदिके
विभक्तिं योजयित्वा प्रयोगं कर्तुं शक्नुमः। यथा रामः, रामस्य, हरौ, हरेः, वनानां, जनेषु इत्यादिकम्। अतः पदलक्षणे कीदृशाः वर्णाः, कीदृशः वर्णसमूहः इत्युक्तं प्रयोगार्ह वर्णसमूहः। घटः इत्यत्र तु विभक्तिः अस्ति, तद् प्रातिपदिकं न, अतः प्रयोगार्हता विद्यते। अतः घटः इति पदं भवति। राम, हरि इति पदं भवितुं नार्हति इति प्रयोगार्हाः इति प्रयोगस्य तात्पर्यम्। पुनः वर्णाः पदं प्रयोगार्हाः नन्वितैकार्थबोधकाः अनन्विताः वर्णाः इत्युक्तम्। तत् किमर्थम्? अनन्वितेति वाक्यमहावाक्ययोः। अनन्विता इति पदेन वाक्यं महावाक्यं च बोध्यते। वाक्यं नाम जानीमः पदसमूहः वाक्यं। तत्र कथम्? उदाहरणार्थमिदं वन्दे शिवं शङ्करम् इति वाक्यम् अस्ति। तस्य अन्वयः कथं? शङ्करं शिवं वन्दे इति। अनन्वितं न, तदन्वितं। शङ्करम् इत्यस्य सम्बन्धः केन सह वर्तते? वन्दे इत्यनेन सह वर्तते। अतः परस्परं सम्बद्धः वर्णः, अर्थेन सम्बद्धः वर्णसमूहः तद्। परन्तु पदे तथा नास्ति। घ इत्यस्य अर्थेन सह ट इत्यस्य अर्थस्य अन्वयः नास्ति। अनन्वितरूपेण एव तिष्ठति। घटः इति पदे घकारः टकारश्च। अतः अनन्विताः इति वाक्यमहावाक्ययोः व्यावृत्तये उक्तं। व्यावृत्तिः इत्युक्ते अनन्विताः इति न वदामः चेत् वर्णाः प्रयोगार्हाः। शङ्करं वन्दे इति वर्णाः प्रयोगार्हाः। शङ्करम् इति विभक्तिः अस्ति, प्रातिपदिकं न। वन्दे इति क्रियापदं, तदपि प्रयोगार्हम्। एकार्थबोधकाः, एकार्थं बोधयन्ति शङ्कराः इति पदम्। अतः प्रयोक्तुं शक्यते। तदपि शङ्करं वन्दे इति वाक्यसमूहः इति पदद्वयम् एकमेव पदं भवतु इति वक्तुं न शक्यते। किमर्थं? तत्र अन्वयः अपेक्षते, पदे तु अन्वयः नापेक्षते इति कृत्वा। तृतीयं किम्? एकार्थबोधकाः, अर्थबोधकाः इत्युक्तम्। अनर्थबोधकाः अपि सन्ति। अनर्थः इत्युक्ते कुत्रचित् अनेकान् वर्णान् एवमेव योजयामः चेत् कोऽप्यर्थः न भवति। घटः इति वदामः चेत् कश्चन अर्थः अस्माकं बुद्धौ उपतिष्ठते। उपतिष्ठते नाम बुद्धौ स्फुरति। घटः इत्युक्ते कपालद्वयं भवति, कलशरूपेण भवति, सः घटः इति। परन्तु कचटतप इति वदामः चेत्, उदाहरणार्थमिदम् उक्तम्, अथवा गजडदब इति वदामः चेत् कोऽपि अर्थः अस्माकं मनसि स्फुरति वा? न स्फुरति। अतः अर्थबोधकाः इति पदं प्रयुक्तं। नो चेत् कचटतप इत्यत्र विभक्तिं योजयामः, कचटतपः इति। तदानीं प्रयोगार्हत्वं भवति। अनन्वितं क इत्यनेन सह च इत्यस्य सम्बन्धः नास्ति, अन्वयः नास्ति। अतः परन्तु अर्थबोधकत्वं नास्ति इति कृत्वा कचटतप इति पदं भवितुं नार्हति। केवलं घटः, रामः, वनम् इत्यादिकम् एव पदं भवितुम् अर्हति। एवं सति तर्हि पदलक्षणं किमिति जातम् इदानीं? वर्णाः पदं प्रयोगार्हाः अनन्वित एकार्थबोधकाः, अनन्वित ऐकार्थबोधकाः। एकार्थबोधकाः इत्यनेन यद्यपि केचन शब्दाः सन्ति, ते शब्दाः बहून् अर्थान् बोधयन्ति। कः शब्दः अस्ति? उदाहरणार्थं सैन्धवशब्दः अस्ति संस्कृते।
सैन्धवशब्दस्य लवणम् इति एकः अर्थः, अपरः अर्थः अस्ति अश्वः इति। परन्तु युद्धसमये कश्चन सैन्धवम् आनयतु इति वदति चेत् सः लवणं न आनयति, अश्वमेव आनयति। तदानीम् एकमेव अर्थं गृह्णाति। अतः तस्मिन् काले प्रयुक्तः सैन्धवशब्दः एकार्थः अभवत्। पुनः भोजनसमये सैन्धवं परिवेशयतु इत्युक्ते स्थालिकायाम् अश्वम् आनीय न परिवेशयति। किं परिवेशयति? लवणम् एव परिवेशयति। तदानीमपि सैन्धवशब्दस्य एकः एव अर्थः बुध्यति। अतः एकार्थबोधकाः इत्युक्तम्। एवं पदलक्षणं ज्ञातम्। एतेषां पदानां समूहः कः भवति? आकाङ्क्षा, योग्यता, आसक्तियुक्तः पदानां समूहः कः भवति? वाक्यं भवति इति आचार्य विश्वनाथः आदौ वाक्यलक्षणं तदनन्तरं पदलक्षणं च प्रस्तौति। अत्र पदलक्षणे अनन्वितेकार्थबोधकाः वर्णाः इत्यत्र वचनं किम्? एकवचनं वा द्विवचनं वा बहुवचनं वा? वर्णाः इति बहुवचनं। बहुवचनं प्रयुक्तं। किमर्थं बहुवचनं प्रयुक्तं? कदाचित् वर्णद्वयम् अस्ति चेदपि पदं भवति। उदाहरणार्थं च इत्यस्य अव्ययं, च इत्यस्य समुच्चयार्थः इति वदन्ति। तत्र कति वर्णाः सन्ति? वर्णद्वयमेव अस्ति, तथापि तत्पदं भवति। तर्हि वर्णाः इति बहुवचनम् उक्तं किल? विश्वनाथेन दोषः कृतः इति केनचित् उच्यते इति कृत्वा विश्वनाथेनैव स्पष्टीकृतं वर्णाः इति बहुवचनम् अविवक्षितम् इति। यद् बहुवचनं वर्णाः इत्युक्तवान् विश्वनाथः, तद् बहुवचनम् अविवक्षितं। तत्र विवक्षा न करणीया। वर्णद्वयम् अस्ति चेदपि कुत्रचित् पदं भवति। एकः वर्णः अस्ति चेत् अपि कुत्रचित् पदं भवति इति विश्वनाथस्य अभिप्रायः ज्ञातव्यः इति विश्वनाथः स्पष्टीकरोति। तर्हि इदानीं पदलक्षणं ज्ञातम्। अग्रे ग्रन्थं द्रक्ष्यामः। अन्वितेकार्थबोधकाः इत्यत्र अर्थपदम् आगतम्। तर्हि अर्थः कः? सः अर्थः कतिविधः इति अस्माभिः ज्ञातव्यम्। इदानीं मुख्ये विषये वयं प्रविशन्तः स्मः। अर्थः अस्माकम् आलङ्कारिकाणां बहु मुख्यः विचारः भवति। व्यङ्ग्यार्थविषये उपस्थापयितुमेव एवं वाक्यलक्षणं, तदनन्तरं पदलक्षणं, तदनन्तरम् इदानीम् उच्यते वाच्यार्थलक्षणं, तदनन्तरम् उच्यते लक्षार्थलक्षणं। किमर्थं? सर्वमपि व्यङ्ग्यार्थः विशिष्टः, भिन्नः, सुन्दरः अस्ति। कथम् इति प्रतिपादयितुम् एव। तर्हि अर्थः कः? अर्थः कतिविधः इति आदौ वदति। अर्थो वाच्यश्च लक्ष्यश्च व्यङ्ग्यश्चेति त्रिधामतः इति। एतद्विषये विस्तरेण विवरणम् अग्रे दास्यते। इदानीं केवलं नाम्नाम् उपस्थापनं क्रियते। अर्थः कतिविधः? तर्हि त्रिविधः। एतत् सर्वदा स्मर्तव्यम्। अलङ्कारिकाणां मते अर्थः त्रिविधः भवति। कः त्रिविधः? वाच्यः, लक्ष्यः, व्यङ्ग्यः इति। तत्र वाच्योऽर्थो अभिधया बोध्यो, लक्ष्यो लक्षणया तथा व्यङ्ग्यो व्यञ्जनया तास्युः तिस्रः शब्दस्य शक्तयः इति। तर्हि अर्थः कस्माद् ज्ञायते? शब्दाद् ज्ञायते। एकं शब्दम् उच्चारयामः चेदेव कश्चन अर्थः ज्ञायते खलु। एवं शब्दस्य अर्थस्य च परस्परसम्बन्धः विद्यते। अयं शब्दात् अर्थं बोधयति,
यः स एव व्यापारः इत्युच्यते। काव्यप्रकाशकारः कः काव्यप्रकाशकारः? मम्मटः एतं व्यापारम् एव वृत्तिः इति वदति। अग्रे वृत्तिः का, व्यापारः कः इति स्पष्टं भवति। इदानीं विश्वनाथः तिस्रशब्दस्य शक्तयः इति उक्तवान्। इयं शक्तिः एव अन्यैः वृत्तिः इत्युच्यते, व्यापारः इति च उच्यते। इदानीं शब्दात् अर्थः ज्ञातव्यः। एकस्मात् शब्दात् अर्थः कथं ज्ञायते? तदर्थं मध्ये कश्चन व्यापारः आवश्यकः। स एव व्यापारः शक्तिपदेन विश्वनाथेन उच्यते। तर्हि सः व्यापारः अपि त्रिविधः। किमर्थम्? अर्थः त्रिविधः खलु, अतः व्यापारः त्रिविधः। वाच्योर्थो अभिधया बोध्यो। यः वाच्यः इत्यर्थः अस्ति सः कया शक्त्या बोध्यते? अभिधया। अभिधा इति शक्ति। अभिधा महाप्राणः भकारः धकारश्च अभिधा इति। एतद् लिखन्तु। त्रयः अर्थाः वाच्यार्थः, लक्ष्यार्थः, व्यङ्ग्यार्थः इति। पुनः तिस्रः शक्तयः अभिधा, लक्षणा, लक्ष्यार्थस्य लक्षणा, व्यङ्ग्यार्थस्य व्यञ्जना इति। एवं त्रयः अर्थः, तिस्रः शक्तयः च उक्ताः। तर्हि कस्य अर्थस्य का शक्तिः इति ज्ञाने तु क्लेशः नास्ति। वाच्यार्थस्य अभिधा, एतत् किञ्चित् स्मर्तव्यं। वाच्यार्थः एव अभिधेयः अर्थः इत्यपि उच्यते। अतः वाच्यार्थस्य का शक्तिः? अभिधा शक्तिः। लक्ष्यार्थस्य उपस्थितौ का शक्तिः? लक्षणा इति शक्तिः। लक्ष्य लक्षण ज्ञायते। व्यङ्ग्यार्थस्य उपस्थितौ व्यञ्जना इति शक्तिः। एवं तर्हि त्रयः अर्थाः, तिस्रः शक्तयश्च सन्ति। एतेषां विषये एव समग्रः तृतीयपरिच्छेदः प्रवर्तते। कः वाच्यार्थः, कः लक्ष्यार्थः, कः व्यङ्ग्यार्थः इति। किञ्चित् अद्यैव अभिधा इत्युक्ते का जानीमः। वाच्यार्थस्य उपस्थापने या वृत्तिः सहकरोति सा वृत्तिः अभिधा इति। तस्याः अभिधायाः लक्षणम् उक्तं वर्तते। तत्र संकेतितार्थस्य बोधनादग्रिमाभिधा इति। इदम् अभिधायाः लक्षणं वयम् अग्रिमकक्षायां श्रोष्यामः। मधुरभाषा संस्कृतम्, मृदुलभाषा संस्कृतम्, मृदुलमधुरमनोहरामृततुल्यभाषा संस्कृतम्।